वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरात् आगतवान्। हैदराबाद नगरे पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये संस्कृत आचार्यः अहमस्मि। अद्य तृतीया समासे विभाषा जसि इति सूत्रद्वयमधिकृत्य मया अध्याप्यते। भवतां सौकर्याय अस्मिन् पाठे ये मुख्याः अंशाः वर्तन्ते तान् अधिकृत्य संग्रहेण वदामि। प्रथमतः उपोद्घातः मया उच्यते। तृतीया समासे इति सूत्रस्य अर्थः वर्ण्यते। अस्मिन् तृतीया समासे इति सूत्रे समासग्रहणे अनुवर्तमाने पुनः समासग्रहणस्य प्रयोजनं वर्ण्यते। तादर्थ्यात् ताच्छब्द्यम् इति भाष्यवचनस्य अर्थः तृतीया समासार्थानि पदानि तृतीया समासः इति उच्यते। अत्र च तादर्थ्यं लौकिकवाक्यगतं मासेन पूर्वाय देहि इति भाष्योदाहरणमेव तत्र प्रमाणम्। अथवा समासग्रहणस्य एतत् प्रयोजनं योगाङ्गं यथा उपजायेत इति। सति च योगाङ्गे योगविभागः करिष्यते तृतीया असमासे इति। तत्र योगविभागेन सम्पन्ने तृतीया इति प्रथमसूत्रे एवम् अर्थः भवति। तृतीया समासरूपाणि सर्वाद्यन्तानि सर्वनामसंज्ञानि न भवन्ति। मासपूर्वाय देहि असमासे इति द्वितीयं सूत्रं। तृतीयान्तात् पराणि सर्वादीनि सर्वनामसंज्ञानि न भवन्ति इति। असमासे इति योगविभागेन लब्धस्य द्वितीयसूत्रस्य अर्थः मासेन पूर्वाय देहि इत्युदाहरणम्। अन्ततः विभाषा जसि इति सूत्रस्य अर्थः वर्ण्यते, उदाहरणं दीयते, जसि इत्यस्य प्रयोजनमपि उच्यते। इदानीम् अस्य पाठस्य उपोद्घातः मया उच्यते। तृतीया समासे इति एकपदं सूत्रम् इदं। न बहुव्रीहौ इति सूत्रात् न इत्यनुवर्तते। सर्वादीनि सर्वनामानि इत्यतः सर्वनामपदमनुवर्तते। सर्वाद्यन्त तृतीया समासः सर्वनामसंज्ञः न भवति इति सूत्रस्य अर्थः मासपूर्वाय देहि इत्युदाहरणम्। मासेन पूर्वः मासपूर्वः इति अयं तृतीया तत्पुरुष समासः। अतः मासपूर्वशब्दस्य सर्वादीनि सर्वनामानि इति सूत्रेण सर्वनामसंज्ञायां प्राप्तायाम् अनेन तृतीया समासे इति सूत्रेण तन्निषेधे सर्वनामसंज्ञा प्रयुक्त स्मै आदेशस्य ङे प्रत्ययस्य अभावे मासपूर्वाय इति रूपं भवति, मासपूर्वस्मै इति रूपं न भवति। विभाषा दिक्समासे बहुव्रीहौ इति सूत्रात् समासग्रहणे अनुवर्तमाने पुनः अस्मिन् तृतीया समासे इति सूत्रे समासग्रहणस्य किं प्रयोजनम् इति उच्यते। तादर्थ्यात् ताच्छब्द्यम्
అర్థాత్ తృతీయా సమాసార్థాని పదాని తృతీయా సమాసః ఇతి. అత్ర తాదర్థ్యం కుత్ర వర్తతే ఇత్యుక్తౌ లౌకికవాక్యగతం ఇదం తాదర్థ్యం ఇత్యుక్తం. మాసేన పూర్వః మాసపూర్వః ఇతి సమాసః ఉక్తః కిల. తత్ర మాసేన పూర్వాయ దేహి ఇతి అథవా మాసేన పూర్వాయ ఇతి లౌకిక విగ్రహవాక్యం. తస్మిన్నేవ లౌకికవాక్యే సర్వనామసంజ్ఞా నిషేధః అనేన సూత్రేణ ఉచ్యతే. అత ఏవ మాసేన పూర్వస్మై ఇది లౌకికవాక్యం నాస్తి, మాసేన పూర్వాయ ఇత్యేవ లౌకికవాక్యం. అయి భోః అయం విశేషः భవద్భిః జ్ఞాతవ్యः. అస్మాభిः న బహువ్రీహౌ ఇతి సూత్రం జ్ఞాతం కిల, మయా అధ్యాపితం, భవద్భిః జ్ఞాతం. తస్య సూత్రస్య అర్ధవర్ణనవేళాయాం తాదర్థ్యాత్ తాచ్ఛబ్దం ఇతి భాష్యవాక్యస్య వర్ణన సందర్భే మయా కిముక్తం భాష్యానుసారేణ తాదర్థ్యం అలౌకిక విగ్రహవాక్యగతం ఇత్యుక్తం. అలౌకిక విగ్రహవాక్యే ఏవ సర్వనామసంజ్ఞా నిషేధః ఇత్యుక్తం. అత ఏవ త్వకంపితా యస్య సహ అహకంపితా యస్య సహ ఇతి లౌకికవాక్యే సర్వనామసంజ్ఞాప్రయుక్తకార్యం కృతం. పరంతు యుష్మద్సు పితృసు అస్మద్సు పితృసు ఇతి అలౌకిక విగ్రహవాక్యే సర్వనామసంజ్ఞా నిషేధాత్ తత్ర అకచ్ ప్రత్యయః న కృతః కింటు కప్రత్యయే ఏవ కృతః. అత ఏవ సమాసే అకచ్ ప్రత్యయః న శ్రుతః కప్రత్యయే ఏవ శ్రుతః త్వత్కపితృకః మత్కపితృకః ఇతి. పరంతు అస్య సూత్రస్య వర్ణన సందర్భే తాదర్థ్యం లౌకికవాక్యగతం ఇత్యుచ్యతే నతు అలౌకికవాక్యగతమితి. స ఏవ విశేషः కథమయమర్థः ఇతి తస్య అంశస్య అధ్యాపనకాలే మయా అవశ్యం ఉచ్యతే. అథవా సమాసగ్రహణస్య ఏతత్ ప్రయోజనం యోగాంగం యథా ఉపజాయేత ఇది భాష్యం. సతి చ యోగాంగే యోగ విభాగः కరిష్యతే. తృతీయా అసమాసే ఇతి. తృతీయా ఇతి లుప్త షష్ఠ్యంతం పదం తృతీయాయాః ఇతి. తృతీయా ఇతి ప్రథమసూత్రస్య అయమర్థః. సమాసే ఇతి పదం అనువర్తతే. తృతీయాయాః సమాసः ఇత్యుక్తో తృతీయా సమాసः. తృతీయా సమాసరూపాణి సర్వాద్యంతాని సర్వనామసంజ్ఞాని న భవంతి ఇత్యర్థః. మాసపూర్వాయ దేహి ఇత్యుదాహరణం. అసమాసే ఇతి ద్వితీయం సూత్రం. తత్ర పర్యుదాసాత్ సమాస భిన్నం సమాస సదృశంచ లౌకికవాక్యం స్వీక్రియతే. ప్రథమతః సూత్రస్య అయమర్థః తృతీయాంతాత్ పరాణి సర్వాదీని సర్వనామసంజ్ఞాని న భవంతి ఇతి. ఇదానీం మాసేన పూర్వాయ దేహి ఇతి లౌకికవాక్యే సర్వనామసంజ్ఞాయాः అభావాత్ మాసేన పూర్వాయ ఇత్యేవ రూపం భవతి. మాసేన పూర్వస్మై ఇది న భవతి. అర్థాత్ లౌకికవాక్యే సర్వనామసంజ్ఞా న ప్రవృత్తా. అంతతః అస్మిన్ పాఠే విభాషాజసి ఇతి సూత్రస్య అర్థः వివ్రియతే. జసాధారం యత్ శ్రీభావాఖ్యం కార్యం
तत्र द्वन्द्वे विकल्पेन सर्वनामसंज्ञा भवति इति सूत्रस्य अर्थः। कथमयमर्थः लब्धः इति अंशः तस्य अंशस्य पाठनकाले मया विव्रियते। इदानीं वर्णाश्रमेतरे वर्णाश्रमेतरकाः इति रूपद्वयं भवति। वर्णाश्च आश्रमाश्च इतरे च। वर्णाश्रमेतर इति शब्दात् जस् प्रत्यये अनेन सूत्रेण सर्वनामसंज्ञा विकल्पेन विधीयते। सर्वनामसंज्ञायां शीभावे वर्णाश्रमेतरे इति रूपं भवति। यदि सर्वनामसंज्ञा न प्रवर्तते तदा प्रथमयोः पूर्वसवर्णः इति सूत्रेण पूर्वसवर्णदीर्घे वर्णाश्रमेतराः इति रूपं भवति। एवम् अस्मिन् सूत्रे जसि इत्यस्य प्रयोजनमपि मया तस्मिन् पाठकाले अवश्यम् उच्यते। तृतीया समासे इति एकपदं सूत्रम् इदम्। सर्वादीनि सर्वनामानि इति सूत्रात् सर्वनामी इति पदम् अनुवर्तते। न बहुव्रीहौ इति सूत्रात् न इत्यनुवर्तते। अयमपि समुदायनिषेधः। अर्थात् न बहुव्रीहौ इत्यादौ यथा समुदायनिषेधः अस्माभिः उक्तः, अत एव महाभाष्ये तत्र प्रियविश्वाय इत्युक्तम्। एवमेव अत्रापि अयं समुदायनिषेधः। सर्वाद्यन्ततृतीयासमासः सर्वनामसंज्ञको न भवति इति सूत्रस्य अर्थः। अत्र च तृतीयासमासः इत्युक्तौ पूर्वसदृशसमोनार्थकलहनिपुणमिश्रश्लक्ष्णैः इति सूत्रात् विहितः यः प्रतिपदोक्तः तृतीयासमासः सः गृह्यते। मासपूर्वाय देहि संवत्सरपूर्वाय देहि इति उदाहरणम्। मासेन पूर्वः मासपूर्वः पूर्वसदृशे इत्यादि सूत्रेण तृतीया तत्पुरुषः तत्र कृतः। मासपूर्वशब्दात् चतुर्थी एकवचने ङे प्रत्यये मासपूर्वा ङे इति स्थिते अयं सर्वाद्यन्ततृतीयासमासः भवति इति कृत्वा अनेन सूत्रेण सर्वनामसंज्ञा निषेधे सर्वनाम्नस्मै इति सूत्रेण स्मय्यादेशः न भवति। मासपूर्वाय इत्येव भवति रामाय इतिवत्। अत्र भवद्भिः इदं ज्ञातव्यं, सर्वादीनि सर्वनामानि इति सूत्रेण नित्यं सर्वनामसंज्ञा प्राप्ता। अथवा पूर्वपरावरे इत्यादि गणपाठपठितेन सूत्रेण वा सर्वनामसंज्ञा प्राप्ता इति भावयन्तु। एवमेव संवत्सरपूर्वाय देहि इत्यपि उदाहरणं। संवत्सरेण पूर्वः संवत्सरपूर्वः तस्मै संवत्सरपूर्वाय इति। संवत्सरपूर्वशब्दात् ङे प्रत्यये अत्रापि पूर्वसदृशे इत्यादि सूत्रेण तृतीया तत्पुरुषसमासे संवत्सरपूर्वः इति रूपं भवति। संवत्सरपूर्वशब्दात् ङे प्रत्यये सर्वादीनि सर्वनामानि इति सूत्रेण नित्यं सर्वनामसंज्ञा प्राप्ता, परन्तु तृतीयासमासे इति सूत्रेण सा निषिद्धा इति कृत्वा सर्वनामसंज्ञायाः भावात् सर्वनाम्नस्मै इति सूत्रेण स्मयादेशः न भवति। किन्तु रामाय इतिवत् संवत्सरपूर्वाय इति रूपं भवति। अत्र विभाषा दिक्समासे बहुव्रीहौ इति सूत्रात् समासग्रहणे अनुवर्तमाने पुनः समासग्रहणं किमर्थं सूत्रे कृतम्
इति प्रश्नः अस्ति। पुनः उपात्तस्य समासग्रहणस्य इदं प्रयोजनम्। अयं तृतीयसमासः प्राथमकल्पिकः यस्मिन् ऐकपद्यम् ऐकस्वर्यम् एकविभक्तित्वं च इति अस्ति। तादर्थ्यात् ताच्छब्द्यम् तृतीयासमासार्थानि पदानि तृतीयासमासः इति। यत् तादर्थ्यात् ताच्छब्द्यं तस्येदं ग्रहणं भवति। एतादृश अर्थलाभाय एव पुनः सूत्रे समासग्रहणं कृतमिति भवद्भिः भावनीयम्। अस्ति तादर्थ्यात् ताच्छब्द्यमिति किल इतः प्राक् मया उक्तम्। इदं वाक्यम् एकं वारं न बहुव्रीहौ इति पाठ अध्यापनकाले आगतमिति भवद्भिः अवश्यं स्मर्तव्यम्। इदानीं तत्र किमुक्तमिति एकं वारं स्मारयामि। कुतः तत्रोक्तं कुतः स्मारणीयम् इत्युक्तौ अयभोः विशेषः अस्ति। तत्र यदुक्तं तस्य किञ्चित् विपरीतरूपेण अर्थः स्वीकृतः अत्र। अतः एकं वारं तत्र किमुक्तमिति अहं स्मारयामि। न बहुव्रीहौ इति सूत्र अध्यापनकाले तादर्थ्यात् ताच्छब्द्यम् इत्युक्त्वा बहुव्रीह्यर्थानि पदानि बहुव्रीहिः इत्युक्तं। तादर्थ्यं कुत्र वर्तते? बहुव्रीह्यर्थः कुत्र वर्तते इत्युक्तौ लौकिकविग्रहवाक्ये तादर्थ्यं नास्ति। तस्य लौकिकविग्रहवाक्यस्य पृथगेव प्रयोगात्। अतः लौकिकविग्रहवाक्ये सर्वनामसंज्ञाप्रतिषेधः नास्ति। लौकिकविग्रहे सर्वनामसंज्ञा प्रवर्तते एव। अत एव तत्र लौकिकविग्रहवाक्यम् एवमुक्तम् अस्माभिः। त्वकम्पिता यस्य सः अहकम्पिता यस्य सः इति। पश्यन्तु, तयोः लौकिकविग्रहवाक्ययोः अस्माभिः सर्वनामसंज्ञा कृता, सर्वनामसंज्ञा प्रयुक्तं कार्यमपि कृतं। तादर्थ्यम् अलौकिकविग्रहवाक्ये एव इति तत्र उक्तम्। अतः युष्मद्सु पितृसु अस्मद्सु पितृसु इति अलौकिकविग्रहवाक्ये एव सर्वनामसंज्ञाप्रतिषेधः। तत्र सर्वनामसंज्ञाप्रयुक्तः अकच् प्रत्ययः न प्रवर्तते, किन्तु कप्रत्यये एव। स एव कप्रत्ययः अलौकिकविग्रहवाक्ये कृतः समासेपि श्रूयते त्वत्कपितृकः मत्कपितृकः इति। यदि अकच् प्रत्ययः क्रियेत तदानीं त्वकत्पितृकः मकत्पितृकः इति श्रूयेत। एवञ्च न बहुव्रीहौ इति सूत्रे तादर्थ्यात् ताच्छब्द्यमित्यत्र तादर्थ्यम् अलौकिकविग्रहवाक्यगतम् इति अस्माभिरुक्तमिति एकं वारं भोः भवन्तः सर्वे स्मरन्तु। प्रकृतसूत्रे तृतीयासमासे इति सूत्रे तादर्थ्यात् ताच्छब्द्यमित्यस्य अर्थः एवं विव्रियते। इदं तु उक्तप्रायमेव। समासग्रहणे अनुवर्तमाने पुनः समासग्रहणेन इदं ज्ञायते यत् तादर्थ्यात् ताच्छब्द्यं तस्येदं ग्रहणमिति। तृतीयासमासार्थानि पदानि तृतीयासमासः इति। तादर्थ्यं कुत्र वर्तते? लौकिकवाक्ये। एवञ्च लौकिकवाक्ये एव सर्वनामसंज्ञाप्रतिषेधः। अत एव मासेन पूर्वः अथवा मासेन पूर्वाय देहि इति लौकिकविग्रहवाक्यम् अस्माभिरुच्यते। अत्र तादर्थ्यं लौकिकवाक्यगतम् इति कथमुक्तं? यतः समासस्य तादर्थ्यं
अलौकिकविग्रहवाक्ये खलु भवति। लौकिकविग्रहवाक्ये इति अत्र किञ्चिद् वैपरीत्येन कथमुच्यते? लौकिकविग्रहवाक्यगतम् इदं तादर्थ्यमिति कथमुच्यते इत्युक्तौ मासेन पूर्वाय देहि इति भाष्योदाहरणमेव तत्र प्रमाणम्। तत्र भाष्यकारैः मासेन पूर्वाय देहि इति प्रयुक्तम्। यदि लौकिकविग्रहवाक्ये सर्वनामसंज्ञा स्यात् तर्हि भाष्यकारैः मासेन पूर्वस्मै देहि इति प्रयोक्तव्यं। तथा न प्रयुक्तम्। अतो ज्ञायते अत्र तादर्थ्यं लौकिकविग्रहवाक्यगतम्, अतः तत्रैव सर्वनामसंज्ञाप्रतिषेधः प्रवर्तते इति। अत्र तृतीयासमासे इति सूत्रस्य अर्थवर्णनसन्दर्भे तादर्थ्यं लौकिकवाक्यगतम् इति उक्तं किल? कथम् इति एकं वारम् अस्माभिः परिशीलनीयम्। लौकिकवाक्ये च तादर्थ्यं लोकदृष्ट्या उक्तम् इति भावनीयं। तत्र प्रदीपव्याख्याम् उद्योतव्याख्याञ्च इति परिशीलयामः तर्हि अयम् अर्थविशेषः ज्ञातो भवति। लोकदृष्ट्या तादर्थ्यं लौकिकवाक्यगतम् इति भाष्ये उक्तमिति अस्माभिः भावनीयं। तत्र उद्योते किमुक्तं? लोको हि तस्मादेव लौकिकवाक्यात् तां वृत्तिं निष्पन्नां मन्यते इति तत्र उक्तम्। अतः भाष्यानुपपत्तिः नास्ति। अन्यथा लौकिकविग्रहवाक्यस्य पृथगैव प्रयोगात् समासतादर्थ्याभावात् लौकिकवाक्यगतं तादर्थ्यमिति भाष्योक्तिः अनुपपन्ना स्यात्। एवञ्च मासेन पूर्वाय देहीति भाष्य उदाहरणदर्शनेन अयं निषेधः लौकिकवाक्ये इति ज्ञायते। भवतु लौकिकवाक्ये अयं निषेधः भवेत्। मासेन पूर्वाय इति लौकिकवाक्ये सर्वनामसंज्ञानिषेधः प्रवर्तताम्, परन्तु मासपूर्वाय इति तृतीयासमासे समुदायस्य निषेधः कथं भवति इत्युक्तौ अत्र इदं समाधानं तृतीयासमासे इति सूत्रम् आवर्तते। एकस्य तृतीयासमासे इति सूत्रस्य लौकिकवाक्ये सर्वनामसंज्ञायाः प्रतिषेधः, तृतीयासमासे इति सूत्रेण मासपूर्वाय इति मुख्ये समासे निषेधः इति अस्माभिः ज्ञातव्यम्। लौकिकवाक्ये अयं सर्वनामसंज्ञा निषेधः इति विषयस्य उपपादनार्थं महाभाष्ये अथवा इत्यादिना किञ्चित् समाधानान्तरम् उक्तम्। तदिदानीम् उपपाद्यते। अस्मिन् तृतीयासमासे इति सूत्रे विभाषा दिक्समासे बहुव्रीहौ इति सूत्रादेव समासग्रहणे अनुवर्तमाने, पुनः समासग्रहणं व्यर्थं सत् ज्ञापयति। योगाङ्गं यथा उपजायेत इति। योगरूपम् अङ्गम् अष्टाध्याय्याः इत्यर्थः। सति च योगाङ्गे योगविभागः करिष्यते। तृतीया असमासे इति। तृतीया इत्यत्र सम्बन्धसामान्यार्थकषष्ठ्याः
सौत्रत्वात् लुकु तृतीयायाः इत्यर्थः। एवञ्च पुनः सूत्रे अस्मिन् कृतं समासग्रहणं योगविभागार्थम् इति अस्माभिः मन्तव्यम्। तेनैव योगविभागेन लौकिकवाक्ये सर्वनामसंज्ञायाः लौकिक तृतीयासमासस्य लौकिकवाक्ये सर्वनामसंज्ञायाः प्रतिषेधः सिद्ध्यति इति अस्माभिः मन्तव्यम्। इदानीं तृतीयासमासे इत्यत्र योगविभागः करिष्यते इत्युक्तं किल। तृतीया इति प्रथमसूत्रं, सौत्रत्वात् षष्ठ्याः लुक् इत्यपि अस्माभिरुक्तं। समासे इति पदमनुवर्तते, तृतीयायाः समासे इत्यर्थः। सर्वनामपदम् अनुवर्तते, न इत्यप्यनुवर्तते। एवञ्च तृतीयासमासरूपाणि सर्वाद्यन्तानि सर्वनामसंज्ञानि न भवन्ति इति सूत्रस्य अर्थः फलितः। मासपूर्वाय देहि संवत्सरपूर्वाय देहि इत्युदाहरणम्। मासेन पूर्वः मासपूर्वः इति तृतीया तत्पुरुषसमासः। सर्वाद्यन्तः तृतीयासमासः अयं मासपूर्व इति। एवं संवत्सरेण पूर्वः संवत्सरपूर्वः इति। अत्र मासपूर्वशब्दस्य अनेन तृतीया इति प्रथमसूत्रेण सर्वनामसंज्ञा निषेधात् सर्वनाम्नस्मै इति सूत्रेण स्मय्यादेशः न भवति, मासपूर्वाय संवत्सरपूर्वाय इति रूपे भवतः। असमासे इति द्वितीयं सूत्रम्। असमासे इति पर्युदासः। न समासे असमासे इति समासभिन्ने समाससदृशे च इत्यर्थः। समासभिन्नं समाससदृशं च लौकिकविग्रहवाक्यं स्वीक्रियते अत्र। तृतीया इति प्रथमसूत्रम् अत्र अनुवर्तते। तृतीयायाः इत्यत्र सौत्रत्वात् षष्ठ्याः लुक् इत्युक्तं किल। सम्बन्धसामान्यार्थकः सः शब्दः इत्युक्तं किल। एवञ्च सम्बन्धसामान्यार्थः इत्युक्तौ अत्र पञ्चम्यर्थः स्वीक्रियते। एवञ्च तृतीयान्तात् पराणि सर्वादीनि सर्वनामसंज्ञानि न भवन्ति इति सूत्रस्य अर्थः फलितः। मासेन पूर्वाय देहि इत्युदाहरणम्। मासेन पूर्वाय इति लौकिकवाक्ये असमासे इति द्वितीयसूत्रेण सर्वनामसंज्ञानिषेधात् पूर्वाय इत्येव भवति, पूर्वस्मै इति न भवति। विभाषाजसि इति द्वितीयं सूत्रम् इदानीं मया अध्याप्यते। विभाषाजसि इति पदच्छेदः। सर्वादीनि सर्वनामानि इति सूत्रात् सर्वनामपदम् अनुवर्तते। द्वन्द्वे च इति सूत्रात् द्वन्द्वे इत्यनुवर्तते। जसि इत्यत्र जसः इहि जसिः इति समासः वक्तव्यः। षष्ठी तत्पुरुषसमासः। जसः इति षष्ठ्यन्तं पदं, तेन साकम् इशब्देन समासः षष्ठी तत्पुरुषसमासः। जसः इहि जसिः इति। जसि शब्दः सूत्रे जसीति पदं लुप्तसप्तम्यन्तं लुप्तद्वितीयान्तं वा वक्तव्यम्। यतः सूत्रस्य अर्धवर्णनवेलायां जसि इति पदं स्वीकृत्य सप्तम्यर्थो वा द्वितीयार्थो वा वर्ण्यते। जसः इहि इत्यत्र इकारेण ईकारस्य ग्रहणं। यतः अनेन सूत्रेण विकल्पेन सर्वनामसंज्ञा विधीयते किल।
इकाररूपस्य सर्वनामकार्यस्य कुत्राप्यभावात् अत्र इकारपदेन इकारस्य ग्रहणं नास्ति, किन्तु ईकारस्य ग्रहणम्। ईकाररूपं सर्वनामकार्यं तु वर्तते। जससि इति सूत्रेण जसः यः शी आदेशः सः ईकारात्मकः। अतः जसः इः जसिः इति यदा उक्तं जसः ईकाररूपात्मककार्ये कर्तव्ये इति। अत एव सिद्धान्तकौमुद्यां जसः अथवा जसाधारं यत् शीभावाख्यं कार्यम् इत्युक्तम्। अत्र जसः इः जसिः इत्युक्तत्वात् जसः यत् ईकारात्मकं कार्यं तत्प्रत्येव इयं विभाषा, अर्थात् वैकल्पिकसर्वनामसंज्ञा। अर्थात् किमागतं द्वन्द्वसमासे जसः शीभावकार्ये कर्तव्ये एव इयं वैकल्पिकसर्वनामसंज्ञा प्रवर्तते। सर्वनामसंज्ञा प्रयुक्तं कार्यम् अपरमप्यस्ति अकच् प्रत्ययः, परन्तु अकच् प्रत्ययः न भवति इति भवद्भिः ज्ञातव्यम्। एवञ्च सिद्धान्तकौमुद्यां विभाषाजसि इति सूत्रस्य अयमर्थः एवं वर्णितः। जसाधारं यत् शीभावाख्यं कार्यं तत्र कर्तव्ये द्वन्द्वे सर्वनामसंज्ञा वा स्यात् इति। वर्णाश्च आश्रमाश्च इतरे च इति लौकिकविग्रहे इतरेतरयोगद्वन्द्वे वर्णाश्रमेतर शब्दे निष्पन्ने तस्मात् जस् प्रत्यये वर्णाश्रमेतर जस् इति स्थिते तत्र यद्यपि इतरशब्दः सर्वनामसंज्ञकः तथापि सर्वादीनि सर्वनामानि इति सूत्रेण तत्र सर्वनामसंज्ञा न प्रवर्तते। कुतः? द्वन्द्वे च इति निषेधात्। एवञ्च इदानीं वर्णाश्रमेतर शब्दात् जस् प्रत्यये अनेन विभाषाजसीति सूत्रेण जसाधार शीभावाख्ये कार्ये कर्तव्ये विकल्पेन सर्वनामसंज्ञायां सर्वनामसंज्ञा सद्भावे जसषीति सूत्रेण शी आदेशे वर्णाश्रमेतरा ई इति जाते आद्गुणः इति सूत्रेण गुणे वर्णाश्रमेतरे इति रूपं भवति। सर्वनामसंज्ञायाः अभावपक्षे जसषीति सूत्रेण शी आदेशः न भवति, किन्तु वर्णाश्रमेतराः इत्येव रूपं भवति। तत्र प्रथमयोः पूर्वसवर्णः इति सूत्रेण पूर्वसवर्णदीर्घे वर्णाश्रमेतराः इति। सर्वनामसंज्ञायां शी आदेशः भवति, सर्वनामसंज्ञायाः अभावे शी आदेशः न भवति। इदानीं किमुक्तं जसः इः जसिः इति व्याख्यानेन शीभावं प्रत्येव सर्वनामसंज्ञा इत्युक्तं। कुतः? वर्णाश्रमेतरशब्दस्य सर्वनामसंज्ञायां सर्वनामसंज्ञाप्रयुक्तं कार्यं शीभावः भवेत्, अथवा अव्ययसर्वनाम्नाम् अकच् प्राक्टेः इति सूत्रेण अकच् प्रत्ययो वा भवेत्। परन्तु अनेन सूत्रेण जसः
श्रीभावे कर्तव्ये एव विकल्पेन सर्वनामसंज्ञा भवति इत्युक्तत्वात् अत्र सर्वनामसंज्ञायां श्री आदेशः भवति, अकच् प्रत्ययस्तु न भवति। अतः अकच् प्रत्ययस्य अभावे कुतः सर्वनामसंज्ञा प्रयुक्तकार्यम् अकच् प्रत्ययः, परन्तु केवलं श्रीभावविषये एव सर्वनामसंज्ञा प्रवर्तते इत्युक्तत्वात् अकच् विषये सर्वनामसंज्ञायाः अभावात् अकच् प्रत्ययः अत्र न प्रवर्तते, किन्तु स्वार्थे कप्रत्यये एव भवति अथवा अज्ञाताद्यर्थे कप्रत्यये एव भवति। एवञ्च वर्णाश्रमेतरकाः इति रूपं भवति। अत्रायं प्रश्नः वर्तते, अयि भोः वर्णाश्रमेतरशब्दस्य अकच् प्रत्ययेपि वर्णाश्रमेतरकाः इति रूपं भवति। यतः अव्ययसर्वनाम्नाम् अकच् प्राक् टेः इति सूत्रेण टेः प्राक् अकच् प्रत्यये वर्णाश्रमेतरक शब्दः निष्पन्नो भवति। कप्रत्ययेपि वर्णाश्रमेतरक इति शब्द एव निष्पन्नो भवति। अतः अकच् प्रत्ययवारणे किं प्रयोजनमस्ति अत्र इत्युक्तौ उच्यते, यदि वर्णाश्रमेतरशब्दस्य अकच् प्रत्ययः स्यात् तर्हि सः अकच् प्रत्ययः कुत्र गतः? वर्णाश्रमेतरशब्दे रवर्णे यः टिभागः अकारः तस्मात् पूर्वम् अकच् प्रत्ययः कृतः। अतः यदि अकच् प्रत्ययः क्रियते तर्हि तन्मध्यपतितः तद्ग्रहणेन गृह्यते इति कृत्वा अकच् प्रत्ययविशिष्टः वर्णाश्रमेतरकशब्दः वर्णाश्रमेतरशब्दस्वरूपेण गृह्यते। एवञ्च अकच् प्रत्यये सति वर्णाश्रमेतरका जस् इति स्थिते तस्य अकच् प्रत्ययस्य अव्यवधायकत्वात् ततः अव्यवधानेन परस्य जसः विकल्पेन श्रीभावः प्रसज्येत। यदि कप्रत्ययः स्यात् तर्हि वर्णाश्रमेतरशब्द अनन्तरं कप्रत्ययो जातः। इदानीं वर्णाश्रमेतरशब्दस्य जस् प्रत्ययस्य च मध्ये कप्रत्ययः अस्ति। एवञ्च कप्रत्ययेन व्यवधानात् विभाषाजसि इति सूत्रेण द्वन्द्वसमासात् अव्यवहितपरः जस् प्रत्ययः नास्ति इति कृत्वा तत्र कप्रत्ययेन व्यवधानात् जससि इति सूत्रेण श्रीभावः न प्रवर्तते। कुतः? अनेन सूत्रेण सर्वनामसंज्ञायाः अप्रवृत्तेः। अयि भोः अनेन सूत्रेण वैकल्पिकसर्वनामसंज्ञा मास्तु, कप्रत्ययेपि वर्णाश्रमेतरकाः इत्यत्र सर्वादीनि सर्वनामानि इति सूत्रेण कुतः सर्वनामसंज्ञा न प्रवर्तते इत्युक्तौ द्वन्द्वे च इति प्रतिषेधात्। एवञ्च अकच् प्रत्यये सति वर्णाश्रमेतरके वर्णाश्रमेतरकाः इति अनिष्टरूपद्वयस्य आपत्तिः। कप्रत्यये तु वर्णाश्रमेतरकाः इति एकस्यैव इष्टस्य रूपस्य सिद्धिः। अतः एतत् सिद्ध्यर्थम् अकच् प्रत्ययवारणार्थं कुत्र वर्णाश्रमेतर जस् इत्यवस्थायाम् अकच् प्रत्ययवारणार्थं विभाषाजसि इति सूत्रे जसः इहि जसिः इति व्याख्यानं कृतं। जसाधारं यत् श्रीभावाख्यं कार्यं तस्मिन्नेव द्वन्द्वे विकल्पेन सर्वनामसंज्ञा प्रवर्तते इत्युक्तम्। एवञ्च इष्टरूपसिद्धिः इति सर्वं समञ्जसम्।